श्रीवेङ्कटेश्वर शरणागतिस्तोत्रम् शेषाचलं समासाद्य कश्यपाद्या महर्षयः वेङ्कटेशं रमानाथं शरणं प्रापुरञ्जसा कलिसन्तारकं मुख्यं स्तोत्रमेतज्जपेन्नरः सप्तर्षिवाक्प्रसादेन विष्णुस्तस्मै प्रसीदति। कश्यप उवाच कादिह्रीमन्तविद्यायाः प्राप्यैव परदेवता कलौ श्रीवेङ्कटेशाख्यातामहं शरणं भजे। अत्रिरुवाच अकारादिक्षकारान्तवर्णैर्यः प्रतिपाद्यते कलौ स वेङ्कटेशाख्यः शरणं मे रमापतिः। भरद्वाज उवाच भगवान् भार्गवीकान्तो भक्ताभीप्सितदायकः भक्तस्य वेङ्कटेशाख्यो भरद्वाजस्य मे गतिः। विश्वामित्र उवाच विराड् विष्णुर्विधाता च विश्वविज्ञानविग्रहः विश्वामित्रस्य शरणं वेङ्कटेशो विभुः सदा। गौतम उवाच गौर्गौरीशप्रियो नित्यं गोविन्दो गोपतिर्विभुः शरणं गौतमस्यास्तु वेङ्कटाद्रिशिरोमणिः। जमदग्निरुवाच जगत्कर्ता जगद्भर्ता जगद्धर्ता जगन्मयः जमदग्नेः प्रपन्नस्य जीवेशो वेङ्कटेश्वरः। वसिष्ठ उवाच वस्तुविज्ञानमात्रं यन्निर्विशेषं सुखं च सत् तद्ब्रह्मैवाहमस्मीति वेङ्कटेशं भजे सदा। सप्तर्षिरचितं स्तोत्रं सर्वदा यः पठेन्नरः सोऽभयं प्राप्नुयात् सत्यं सर्वत्र विजयी भवेत् इति सप्तर्षिभिः कृतं श्रीवेङ्कटेश्वर शरणागतिस्तोत्रं सम्पूर्णम्।